श्रीविष्णोः पञ्जरस्तोत्रम्। हरिरुवाच। प्रवक्ष्याम्यधुना ह्येतद् वैष्णव्यं पञ्जरं शुभम्। नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम्। प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। गदां कौमोदकीं गृह्ण पद्मनाभ नमोऽस्तु ते। यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः। हलमादाय सौनन्दे नमस्ते पुरुषोत्तम। प्रतीच्यां रक्ष मां विष्णो त्वामहं शरणं गतः। मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम्। उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः। खड्गमादाय चर्माथ अस्त्रशस्त्रादिकं हरे। नमस्ते रक्ष रक्षोघ्न एशान्यां शरणं गतः। पाञ्चजन्यं महाशङ्ख मनुघोष्यं च पङ्कजम्। प्रगृह्य रक्ष मां विष्णो आग्नेयां रक्ष शूकर। चन्द्रसूर्यं समागृह्य खड्गं चान्द्रमसं तथा। नैरऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरिन्। वैजयन्तीं सम्प्रगृह्य श्रीवत्सं कण्ठभूषणम्। वायव्यां रक्ष मां देव हयग्रीव नमोऽस्तु ते। वैनतेयं समारुह्य त्वन्तरिक्षे जनार्दन। मां रक्षस्वाजित सदा नमस्तेऽस्त्वपराजित। विशालाक्षं समारुह्य रक्ष मां त्वं रसातले। अकूपार नमस्तुभ्यं महामीनो नमोऽस्तु ते। करशीर्षाद्यङ्गुलीषु सत्यत्वं बाहुपञ्जरम्। कृत्वा रक्षस्व मां विष्णो नमस्ते पुरुषोत्तम। एतद्युक्तं शङ्कराय वैष्णव्यं पञ्जरं महत्। पुरा रक्षार्थमीशान्या कात्यायन्या वृषध्वज। नाशायामास सायेन चामरान्महिषासुरम्। दानवं रक्तबीजं च अन्याश्च सुरकण्टकान्। एतज्जपन्नरो भक्त्या शत्रून् विजयते सदा। इति श्रीगारुणे पूर्वखण्डे प्रथमां साङ्ख्ये आचारकाण्डे विष्णुपञ्जरस्तोत्रं नाम 13।